Harihi Om. Today, Vishwavasu Samvatsara Ugadi. So, the aligned Kala Purusha Devatas Mahamantralivi. Vishwavasu Samvatsaram. Vaishwanaram bhaje nityam Vishwavasukrutahvayam Naravahana marudham Khadgakhetadharam vibhum. Om Vaishwanarasya paradisyasya sthane Swatejasa bhani. Om Namo Vishwavasu Samvatsara Devatam Vaishwanara Anugraha Prasada Siddhirastu. Uttarayanam. क्लेशापनुत्तये नित्यम् उत्तरायणमाश्रये दिव्यं सन्ध्यनमारूढं सूर्यादिग्रहसंयुतम् ॐ धरणिर्विश्वदर्शतो ज्योतिष्कृदसि सूर्य विश्वमाभासिरोचनम् ॐ नमः उत्तरायणदेवतां सूर्यदेवतानुग्रहप्रसादसिद्धिरस्तु शुक्लपक्षम् दिने दिने च गीर्वाणैर्वह्नीन्द्रियमपूर्वकैः आपूर्यमानपक्षाय नमः श्वेतवपुष्मते ॐ आप्यायस्वमदिन्तम सोमविश्वाभिरूतिभिः भवानः प्रथस्थमः ॐ नमः शुक्लपक्षाधिष्ठानदेवतां सोमानुग्रहप्रसादसिद्धिरस्तु वसंत ऋतुः वसंतमृतुमीडेहं वसंतं व्याघ्रचर्मणि अक्षमालोज्ज्वलकरं ब्रह्मसूत्रविभूषितम् ॐ संवत्सरो वा अग्निर्नाचिकेतः तस्य वसन्तशिरः ग्रीष्मो दक्षिणः पक्षः वर्षाः पुच्छम् ॐ नमो वसंत ऋतुदेवताम् अग्निदेवता अनुग्रहप्रसादसिद्धिरस्तु चैत्रमासं शङ्खचक्रोज्ज्वलकरं किरीटोद्भासिमस्तकं जगदानन्दजनकं मधुमासमुपास्महे ॐ ब्रह्मदेवानजनयतु ब्रह्मविश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मण आत्मना ॐ नमो मधुमासाधिष्ठानदेवतां ब्रह्माणम् अनुग्रहप्रसादसिद्धिरस्तु प्रतिपद पाड्यमे ये हि साक्षादिहाग्ने त्वं देवानां हव्यवाहक शान्तिकर्मणि पूजार्थम् एतां मूर्तिं समाविश ॐ अग्ने नय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् ययोध्यस्मज्जुहुराणमेनो भूयिष्ठां ते नमविक्कं विधेम ॐ नमः प्रतिपत्तितिथिदेवतां अग्निदेवता अनुकूलिता सिद्धिरस्तु शनिवासर पाशदण्डोज्ज्वलभुजद्वयं महिषवाहनं यमं नीलतनुं भीमं शनिवाराधिपं भजे पाशदण्डोज्ज्वलभुजद्वयं महिषवाहनं यमं नीलतनुं भीमं शनिवाराधिपं भजे ॐ इमं यमः प्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविदानः आत्वा मन्त्रा कविशस्तावहन्त्वेन राजन् हविषामादयस्व ॐ नमः शनिवाराभिमानदेवतां यमदेवतानुकूलिता सिद्धिरस्तु उत्तराभाद्र अहिर्मे बुद्धियो भूयान्मुदे प्रोष्ठपदेश्वरः शङ्खचक्राङ्गितकरः किरीटोज्ज्वलमौलिमान् अहिर्मे बुद्धियो भूयान्मुदे प्रोष्ठपदेश्वरः शङ्खचक्राङ्गितकरः किरीटोज्ज्वलमौलिमान् ॐ अहिर्बुद्धियः प्रथमानयेति श्रेष्ठो देवानामुत मातमानुषाणां तं ब्राह्मण सोमपासोम्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमभिकर्मदेवाः प्रोष्ठपदास इति यान् वदन्ति ते बुद्धियं परिषद्यग्स्तुवन्तः अहिगं रक्षन्ति नम सोमसद्य
ఓం నమ ఉత్తరభాద్రాయై ఉత్తరభాద్రా నక్షత్ర దేవతాం అహిర్బుద్ధ్య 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 అనుగ్రహ ప్రసాద సిద్ధిరస్తు. బ్రాహ్మయోగ. బ్రాహ్మో బ్రహ్మకులోద్భూతో మహాన్ ఊర్ధ్వ ముఖస్థితః బ్రహ్మణ్యహితతుష్టిः సన్ తపన్నస్తు సుఖాయ మే. ఓం బ్రాహ్మణే బ్రాహ్మణలభతే క్షత్రాయ రాజన్యం మరుద్భ్యో వైశ్యం తపసే శూద్రం. ఓం నమో బ్రాహ్మాయ యోగదేవత అనుకూలిత సిద్ధిరస్తు. కిమస్తు ఘ్నకరణం. నమః శాంకరతే నిత్యం కిమస్తు ఘ్నాయ శూలినే భస్మోద్భూలిత దేహాయ వేదాంత కృత సద్మనే. ఓం నమ ఇరిణ్యాయ చ ప్రపథ్యాయ చ నమః కిగుం శిలాయ చ క్షయణాయ చ. ఓం నమః కిమస్తు ఘ్నాయ కిమస్తు ఘ్నుకరుణ దేవతాం శూలపాణి అనుగ్రహ ప్రసాద సిద్ధిరస్తు.